वादिराजस्य अपेक्षा। चन्द्रपुरनामके उपमण्डले अनेके ग्रामाः आसन्। तेषु शकटपल्ली अपि अन्यतमा। तस्मिन् ग्रामे अग्रहारे केशवभट्टः नाम कश्चित् पुरोहितः निवसति स्म। आजानुबाहुशरीरं, कर्णयोः सुवर्णाभरणं, मुखे दिव्यतेजः, शुद्धवाक्यपटुत्वम् इत्येतैः गणांशैः युक्तः सः न केवलम् अग्रहारे, अपि तु तस्मिन् उपमण्डले एव उत्तमख्यातिं प्राप्तवान् आसीत्। सर्वेषु अपि गृहेषु शुभकार्यसमये केशवभट्टेन एव अग्रस्थानं प्राप्यते स्म। यः कोऽपि अन्येभ्यः दानकरणविषये एतं पृष्ट्वा एव ददाति स्म। गच्छता कालेन केशवभट्टस्य सम्पादनं त्रिगुणितं प्रवृद्धम्। एतादृशस्य धनिकस्य केशवभट्टस्य एका एव पुत्री आसीत्। तस्याः नाम शारदा इति। सुन्दरी शारदा पितुः शास्त्रज्ञानं, मातुः सङ्गीतज्ञानं च प्राप्य प्रवृद्धा आसीत्। विनयशीला, गृहकार्यकुशलिनी चापि आसीत् सा। केशवभट्टस्य अपारसम्पत्तेः उत्तराधिकारिणी शारदा एव इति ग्रामे सर्वे जानन्ति स्म। अतः बहवः तरुणाः तां परिणेतुम् इष्टवन्तः। एतं विषयं ज्ञातवान् केशवभट्टः, मम जामाता पौरोहित्यज्ञानसम्पन्नः, धनिकः, सुन्दरश्च भवेत्। अहं तं जामातरं विवाहानन्तरं मम गृहे एव स्थापयिष्यामि। स्वपौरोहित्यं तस्य वशं कर्तुम् इच्छामि च इति द्वित्राणि मित्राणि उक्तवान्। एतस्य परिणामतः सर्वत्र वार्ता प्रसृता यत् जामातृविषये केशवभट्टस्य महत्यः अपेक्षाः सन्ति इति। एकदा अग्रहारस्य पार्श्वे विद्यमाने कोप्पलग्रामे केशवभट्टस्य बन्धुगृहे कश्चित् विवाहः सम्पन्नः। कार्यान्तरव्यग्रताकारणतः केशवभट्टः तत्र गन्तुम् अशक्तः जातः। अतः सः पत्नीं पुत्रीं च शकटेन प्रेषितवान्। तं विवाहं वरस्य स्नेहितः वादिराजः अपि आगतः आसीत्। विद्यासम्पन्नः सः अर्थशास्त्रे विशेषपाण्डित्यं प्राप्तवान् आसीत्। धनसम्पद्विहीनः सः चन्द्रपुर उपमण्डलप्रमुखस्य ज्ञानभारकस्य कार्यालये कार्यं कुर्वन् मात्रा सह वसति स्म। कोप्पलग्रामे प्रचलन् विवाहः वादिराजस्य आत्मीयमित्रस्य एव आसीत्। विवाहार्थम् आगतासु महिलासु शारदा नक्षत्रेषु चन्द्रमाः इव विराजते स्म। तां दृष्ट्वा नितराम् आकृष्टः जातः वादिराजः। जीवने ऐदं प्राथम्येन विवाहविषये आसक्तिं प्राप्तवान् वादिराजः। सः स्वस्य अपेक्षां मित्रं राकेशं निवेदितवान्। राकेशः श्यालेन सह एतस्मिन् विषये सम्भाषणं कृत्वा वादिराजम् एवम् उक्तवान्। सा पुरोहितस्य केशवभट्टस्य एकमात्रा पुत्री। जामातृयोग्यताविषये केशवभट्टस्य बह्व्यः अपेक्षाः सन्ति। अतः एतस्य विषयस्य विस्मरणम् एव वरम् इति। मित्रस्य वचनानि श्रुतवतः वादिराजस्य मनसि अपि भावना आगता यत् मम अपेक्षा सफला न भवेत् इति। अहं यद्यपि सुलक्षणः तथापि धनिकः तु न। पौरोहित्ये अपि मम ज्ञानं शून्यमेव। मम केशवभट्टस्य च अपेक्षाः परस्परं विभिन्नाः सन्ति। एकस्य अपेक्षायाः साफल्यार्थम् अन्येन अपेक्षा विस्मरणीया एव भवति इति चिन्तितवान् सः।
एवं चिन्तितवान् वादिराजः शारदा परिणेतव्या इत्येतां स्वस्य अपेक्षां मनसि एव निगूह्य चन्द्रपुरं प्रति गतवान्। केषाञ्चित् दिनानाम् अनन्तरम् आश्वयुजमासः सम्प्राप्तः। चन्द्रपुर उपमण्डलप्रमुखस्य गृहे शरन्नवरात्रोत्सवः आरब्धः। उत्सवसमाप्तेः अनन्तरदिने एव प्रमुखस्य ज्ञानभास्करस्य षष्ट्यब्दपूर्तिकार्यक्रमः करणीयः इति निश्चितम् आसीत्। तं कार्यक्रमं प्रति प्रधानपुरोहितत्वेन कुटुम्बसमेतम् आगन्तव्यम् इति केशवभट्टः विशेषानुरोधपुरस्कारं निमन्त्रितः आसीत्। अतः केशवभट्टः पत्नीपुत्रीभ्यां सह 4 दिनेभ्यः पूर्वमेव चन्द्रपुरं प्राप्तवान्। गतवर्षद्वयतः विभिन्नेषु अवसरेषु वादिराजस्य सत्यप्रियतां व्यवहारकौशलं च अवलोकितवान् आसीत् चन्द्रपुर उपमण्डलप्रमुखः। अतः सः वादिराजम् आहूय तस्य नामादिकं केशवभट्टं निवेद्य वादिराजम् उक्तवान्, वादिराज, अद्य आरभ्य षष्ट्याब्दकार्यक्रमस्य सम्पन्नपर्यन्तम् अपि केशवभट्टेन सह एव भूत्वा भवान् तस्य वचनानुसारं सर्वसिद्धताः अपि करोतु। तस्य किञ्चित् अपि असन्तृप्तिः न भवेत्। एतदर्थं भवान् मम आप्तकार्यदर्शितः 2,000 रूप्यकाणि स्वीकरोतु। एतेषां कार्याणां निमित्तं तस्य उपयोगं करोतु च इति। उपमण्डलप्रमुखस्य अभिमानपात्रस्य वादिराजस्य विषये केशवभट्टस्य मनसि किञ्चिदिव कुतूहलम् उत्पन्नम्। दिनद्वयाभ्यन्तरे तस्य व्यवहारं कार्यदक्षतां च परिशीलितवतः केशवभट्टस्य अभिमानः अपि तस्मिन् उत्पन्नः। अनन्तरदिने केशवभट्टस्य वचनानुसारं वादिराजः पूजामण्डपस्य अलङ्कारं यथा योग्यं कृत्वा दर्शितवान्। सन्तुष्टः केशवभट्टः, वादिराज, मण्डपं बहु सुन्दरम् अस्ति इति उक्तवान्। केशवभट्टस्य श्लाघनवचनानि श्रुत्वा वादिराजेन सह पार्श्वे स्थितः कर्मकरः हरिः अपि सन्तोषम् अनुभवन् यज्ञवेदिकां च नमस्कुर्वन्, स्वामिन्, शुभमुहूर्ते देवं सम्प्रार्थ्य आरब्धं कार्यम् उत्तमम् एव भविष्यति इति उक्तवान्। तत् वचनं श्रुत्वा वादिराजः श्रीहरिं पश्यन्, तर्हि केभ्यश्चित् दिनेभ्यः पूर्वं भवता रामस्य गृहनिर्माणं यत् कृतं तत् किम् अशुभे मुहूर्ते कस्यचित् भूतस्य स्मरणं कृत्वा आरब्धम् इति उपहासपूर्वकं पृष्टवान्। एतं प्रश्नं श्रुतवतः श्रीहरेः मुखम् अवमानेन म्लानं जातम्। वस्तुस्थितिः का इति केशवभट्टेन न ज्ञातम्। अतः सः वादिराजस्य मुखं प्रश्नार्थकदृष्ट्या दृष्टवान्। तदा वादिराजः केशवभट्टम् उद्दिश्य, रामः कश्चित् दरिद्रकृषिकः, पुत्राय गृहं निर्मातव्यम् इति चिन्तयन् सः महता कष्टेन धनसङ्ग्रहणं कृतवान्। सः रामः श्रीहरेः बन्धुः अपि। गृहनिर्माणस्य दायित्वं श्रीहरये दत्त्वा अल्पव्ययेन गृहं यथा निर्मितं भवेत् तथा द्रष्टव्यं भवता इति निवेदितवान्। तदा यदि एषः न शक्यते इति सुस्पष्टम् अवदिष्यत् तर्हि सम्यक् अभविष्यत्। परन्तु एषः विना वचनं गृहनिर्माणकार्यम् अङ्गीकृतवान्, किन्तु अनन्तरकाले कथञ्चित् असमीचीनक्रमेण गृहं निर्मितवान्। तावदेव न, यदा रामः किम् एतत् इति पृष्टवान् तदा एषः उपहासपूर्वकं धनानुगुणं फलम् इति उक्तवान्। इदानीम् अत्र उपमण्डलप्रमुखेण प्रभूतं धनं दीयते इत्यतः सुन्दरीं वेदिकां निर्मितवान् अस्ति। भवतः अभिमानपात्रतां प्राप्तुम् अन्यत् एकं कारणं वदन् अस्ति इति उक्तवान्।
सर्वं श्रुत्वा केशवभट्टः खण्डनदृष्ट्या श्रीहरिं पश्यन् किमपि वक्तुम् उद्युक्तः। तावता वादिराजः, पश्यतु श्रीहरे, भवान् अपि किञ्चित् विद्याभ्यासं कृतवान् अस्ति। अनन्ते एतस्मिन् कालचक्रे विद्यमानानि सर्वाणि दिनानि अपि शुभदिनानि एव। अशुभदिनम् एकम् अपि नास्ति। एतं विषयं सर्वान् ज्ञापयितुम् एव विघ्नेशः चतुर्थ्यां, श्रीकृष्णः अष्टम्यां च जन्म प्राप्तवन्तौ स्तः। किञ्चित् कार्यम् आरब्धुं सफलतां प्राप्तुं च चित्तशुद्धिः एकाग्रता च आवश्यकी, न अन्यत् इति इदानीं वा जानातु इति उक्तवान्। वादिराजस्य वचनं श्रुत्वा आत्मनः कृत्यं समर्थयितुं सर्वथा अशक्तः श्रीहरिः शिरः अवनमय्य ततः निर्गतवान्। तदा केशवभट्टः चिन्तयन् शिरः चालयन् पृष्टवान्, वादिराज, किमपि कार्यं कदापि आरब्धुं शक्यते इति भवतः अभिप्रायः किम् इति। मौनेन सावधानं चिन्तयन् वादिराजः, स्वामिन्, मम अभिप्रायाः विश्वासाः च गृहपुरोहितस्य भवतः मनसि क्लेशजनकाः यदि जाताः स्युः तर्हि कृपया अहं क्षन्तव्यः। इदानीन्तनाः जनाः सर्वम् अपि स्वलाभदृष्ट्या एव पश्यन्ति। एतस्य उत्तमम् उदाहरणं श्रीहरिः एव। एतस्यां परिस्थितौ आचारनियमेभ्यः अपि नीतिनियमाः एव श्रेष्ठाः। साक्षात् भगवान् अपि उत्तमतां निस्वार्थतां च दृष्ट्या मङ्गलम् एव करिष्यति इति ज्ञापनं विद्यावताम् अस्माकं कर्तव्यम् अस्ति इति उक्तवान्। तन्नाम मुहूर्तादिदर्शनम् अयुक्तम् इति वा भवतः आशयः इति पृष्टवान् केशवभट्टः। न तथा, मुहूर्तादिदर्शनं भवतु नाम तेनैव सह नीतियुक्तः व्यवहारः अपि भवतु। अन्याय्यादिमार्गेण कार्यकरणात् प्राप्तस्य असाफल्यस्य कारणं मुहूर्तादिकम् उच्यते यत् तत् अनुचितम्। स्वदोषस्य निगूहनं कृत्वा व्याजकथनम् अनुचितम्। मुहूर्तादीनां दुरुपयोगः सर्वथा अनुचितः इति उक्तवान् वादिराजः। उत्तमं वादिराज, कयाचित् दृष्ट्या आवां द्वौ परस्परं दक्षिणोत्तरध्रुवतुल्यौ चेत् अपि विवेकयुक्तानि भवतः वचनानि माम् आकृष्टवन्ति सन्ति इति उक्तवान्। तत् वचनं श्रुत्वा एकक्षणं वादिराजस्य मुखे कश्चित् प्रकाशः दृष्टः। अनुक्षणं किमपि वक्तुम् उद्युक्तः वादिराजः प्रश्नपूर्वकम् आत्मानं निगृह्य मौनेन स्थितवान्। तत् अवलोकितवान् केशवभट्टः। किं तत् वादिराज, किं वक्तुम् इच्छति भवान्, वदतु धैर्येण इति उक्तवान्। तदा वादिराजः संकोचेन शिरः अवनमय्य, विशेषः कोऽपि नास्ति, भवतः वचनैः अहम् आकृष्टः इति भवान् उक्तवान्। मम अपेक्षा अपि यदि भवतः अपेक्षां वशीकुर्यात् तर्हि कियत् सुन्दरम् अभविष्यत् इति वक्तुम् उद्युक्तः आसम्, तावदेव इति उक्तवान्। तत् श्रुत्वा केशवभट्टः आश्चर्येण, किम् एतत् भवतः अपेक्षा, मम अपेक्षा इत्यादिकम् इति पृष्टवान्। तदा वादिराजः स्वस्य इच्छां विस्तरेण निवेद्य, भवतः पुत्री शारदा सर्वदृष्ट्या अपि योग्या युवतिः, परन्तु एका एव पुत्री इति कारणतः भावी जामाता एवम् एव भवेत् इति, मम गृहे एव तिष्ठेत् इति अपेक्षा कारणम् अयुक्तम् एव खलु इति उक्तवान्। तस्य वचनानि श्रुत्वा हसन् केशवभट्टः, वत्स, अपेक्षा भवतः अस्ति न मम। भवदपेक्षायाः विरुद्धा अपेक्षा कापि मम नास्ति इति उक्तवान्। तदा वादिराजः आश्चर्येण, विद्यमाना पुत्री एका एव इत्यतः जामातृचयने भवता बहवः नियमाः विहिताः इति बहूनां मुखात् मया श्रुतं खलु इति उक्तवान्। तदा केशवभट्टः हसन्,
पुत्री एका भवतु, 10 वा भवन्तु, विवेकिनः पितुः अपेक्षा एका एव भवति, सा तु सद्गुणी जामाता प्राप्येत, पुत्री सुखेन जीवनं कुर्यात् इति। यथा गुडं परितः पिपीलिकाः भवन्ति, तथैव मम सम्पत्तिं दृष्ट्वा अनर्हाः बहवः मम समीपं न आगच्छेयुः इति मत्वा अहं तादृशं नियमविधानरूपम् अस्त्रं प्रयुक्तवान् इति उक्तवान्। भट्टस्य वचनं श्रुत्वा सन्तुष्टः वादिराजः तर्हि इति किमपि वक्तुं यावत् उद्युक्तः, तावता एव शारदया सह आगता भट्टस्य पत्नी पूजामण्डपं द्रष्टुम् आवाम् आगतवत्यौ इति उक्तवती। तदा भट्टः हसन् विवाहमण्डपम् अपि सिद्धम् अस्ति, गत्वा पश्यताम् इति उक्त्वा आश्चर्येण पश्यन्त्यै पत्न्यै वादिराजं प्रदर्श्य, वादिराजः तत्सदृशः कुशली युवकः वा यदि अस्माकं जामाता भवेत् तर्हि शोभनं स्यात् इति ह्यः रात्रौ अहं भवतीं वदन् आसम् खलु, सः एव वादिराजः एषः इति उक्तवान्। पुत्रीं प्रीत्या पश्यन् शारदे, कोप्पलग्रामे प्रवृत्ते विवाहे एतस्य परिचयः जातः अस्ति किल। ह्यः रात्रौ भवत्या मात्रा सह यदा अहम् एतस्मिन् विषये सम्भाषमाणः आसम्, तदा भवती पार्श्वप्रकोष्ठतः कुतूहलेन पश्यन्ती आसीत् खलु। तदा दृष्टं भवत्याः मुखम्, इदानीन्तनं लज्जापूर्णं भवत्याः मुखं च समानं दृश्यते इति उक्तवान्। पितुः वचनात् इतोपि लज्जया शिरः अवनमय्य स्थितवती शारदा। तद्दृष्ट्वा केशवभट्टः आनन्देन, भोः वादिराज, भवतः अपेक्षा पूर्णा जाता खलु इति पृष्टवान्। भाविश्वशुरस्य वचनं श्रुत्वा वादिराजः अपि लज्जाम् अनुभवन्, आम्, इतः पूर्वं भवतः अपेक्षाम् अपि निश्चयेन साधयिष्यामि इति उक्तवान्।